सुभद्रिकायै स्वाहा। इदं सुभद्रिकायै ॐ चक्रदर्शनाय स्वाहा। इदं चक्रदर्शनाय ॐ वायुशिवधाय स्वाहा। इदं ॐ वटगणेशाय स्वाहा। इदं वटगणेशाय ॐ काञ्चीगणेशाय स्वाहा। ॐ पूर्वद्वार हनुमते स्वाहा। इदं ॐ रोहिणीकुण्डाय स्वाहा। इदं रोहिणीकुण्डाय ॐ कल्पकुमाय स्वाहा। इदं कल्पकुमाय ॐ नीलचक्राय स्वाहा। इदं नीलचक्राय ॐ पतितपावनधराय स्वाहा। इदं ॐ वायुराय स्वाहा। इदं हरि ओं रङ्गाय प्रयोक्षमे ॐ राम रामं लक्ष्मणं रामं लक्ष्मणं सीतापतिसुन्दरं काकुत्स्थं करुणाकरं गुणधीप्राप्यं धार्मिकं राजेन्द्रं सत्यसन्दं श्यामलं शान्तवत्सलं लोकाभिरामं रघुरघुरघं राघवं रामाय राम रघुनाथाय स्वाहा। ॐ राम रघुनाथाय ॐ दक्षिणे लक्ष्मणस्य वामे च जनकात्मजा मारुतिजस्य त्वं वन्दे रघुरङ्गं राम रघुनाथाय स्वाहा। रघुनाथाय ॐ राम रघुनाथाय स्वाहा। रघुनाथाय ॐ राम रघुनाथाय स्वाहा। ॐ हरं श्री सीतायै स्वाहा।